श्रीमद्रामायणे सुन्दरकाण्डे पञ्चविंशः सर्गः। तथा तासां वदन्तीनां परुषं दारुणं बहु राक्षसीनाम् असौम्यानां रुरोध जनकात्मजा। एवमुक्ता तु वैदेही राक्षसीभिर्मनस्विनी उवाच परमत्रस्ता बाष्पगद्गदया गिरा न मानुषी राक्षसस्य भार्या भवितुमर्हति। कामं कातदमां सर्वा न करिष्यामि वो वचः। सा राक्षसी मध्यगता सीतासुरसुतोपमा न शर्मलेभे दुःखाथा रावणेन च दर्जिता। वेपते स्मादिकं सीता विशन्ति वाङ्गमात्मनः वनेयूतपरिभ्रष्टा मृगीकोकैरिवार्तिता। सात्वशोकस्य विपुलां शाखामालम्ब्य पुष्पिता चिन्तयामास शोकेन भर्तारं भग्नमानसा। सा स्नापयन्ती विपुलौ तनौ नेत्रजलस्रवैः चिन्तयन्ती न शोकस्य तदान्तम् अधिगच्छति। सा वेपमाना पतिता प्रभाते कदलीयता राक्षसीनां भयत्रस्ता विषण्णवदनाभवत्। तस्या सा दीर्घविपुला वेपन्त्या सीतया तथा ददृशे कम्पिनी वेणे व्यालीव परिसर्पति। सा निःश्वसन्ती दुःखार्ता शोकोपहतचेतना आर्ता व्यसृजदश्रूणि मैथिली विललापः। हा रामेति च दुःखार्ता हा पुनर्लक्ष्मणेति च हा श्वशुर्मम कौसल्ये हा सुमित्रेति भामिनी। लोकप्रवादः सत्योऽयं पण्डितैः समुदाहृतः। अकाले दुर्लभो मृत्युः क्रिया वा पुरुषस्य वा। यत्राहमेवं क्रूराभिः राक्षसीभिर्हार्दिता जीवामि हीना रामेण मुहूर्तम् अपि दुःखिता। एषाल्पपुण्या कृपणा विनशिष्याम् अनादवत् समुद्रमध्येनौ पूर्णा वायुवेगैरिवाहता। भर्तारं तम् अपश्यन्ति राक्षसी वशमागता। सीदामि खलु शोकेन कूलं तोयहतं यथा। तं पद्मदलपत्राक्षं सिंहविभ्रान्तगामिनं धन्या पश्यन्ति मे नाथं कृतज्ञं प्रियवादिनं। सर्वथा तेन हीनाया रामेण विदितात्मना तीक्ष्णं विषं विवास्वाद्य दुर्लभं मम जीवितं। ईदृशं तु मया पापं पुरा जन्मान्तरे कृतं। येनेदं प्राप्यते दुःखं मया घोरं सुदारुणं। जीवितं त्यक्तुमिच्छामि शोकेन महतावृता। राक्षसीभिश्च रक्ष्यन्त्या रामो नासाध्यते मया। दिगस्तु खलु मानुष्यं दिगस्तु परवश्यता। न शक्यं यत्परित्यक्तुम् आत्मचन्देन जीवितम्। इत्यार्षे श्रीमद्रामायणे सुन्दरकाण्डे पञ्चविंशः सर्गः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय। श्रीमद्रामायणे सुन्दरकाण्डे षड्विंशः सर्गः। प्रसक्ताश्रुमुखी त्वेवं ब्रुवन्ती जनकात्मजा। अधोमुखमुखी बाला विलप्तुम् उपचक्रमे। उन्मत्तेव प्रमत्तेव भ्रान्तचित्तेव शोचति। उपावृता किशोरीव विवेष्टन्ती महीतले। राघवस्य प्रमत्तस्य
रक्षसा कामरूपिणा रावणेन प्रमद्याहम् आनीता क्रोशति बलात् राक्षसी वशमापन्ना मत्स्यमाना सुदारुणं चिन्तयन्ती सुदुःखार्ता नाहं जीवितुमुत्सहे न हि मे जीवितेनार्तो नैवार्तै न च भूषणैः वसन्त्या राक्षसी मध्ये विना रामं महारथम् अस्मसारमिदं नूनम् अथवाप्यजरामरं हृदयं मम येनेदं न दुःखेनावशीर्यते दिङ्माम् अनार्यामसतीं याहं तेन विना कृता मुहूर्तम् अपि रक्षामि जीवितं पापजीविता का च मे जीविते श्रद्धा सुखे वा तं प्रियं विना भर्तारं सागरान्तायाः वसुधाया प्रियं वदं विद्यतां भक्ष्यतां वापि शरीरं विसृजाम्यहं न चाप्यहं चिरं दुःखं सहेयं प्रियवर्जिता चरेणापि सव्येन न स्पृशेयं निशाचरं रावणं किं पुनरहं कामयेयं विगर्हितं प्रत्याख्यानं न जानाति नात्मानं नात्मनः कुलं यो नृशंसस्वभावेन मां प्रार्थयितुमिच्छति छिन्ना भिन्ना प्रभिन्ना वा दीप्ता वाग्नौ प्रदीपिता रावणं नोपतिष्ठेयं किं प्रलापेन वशिरम् ख्यातप्राज्ञकृतज्ञश्च सानुग्रोशश्च राघवः सद्वृत्तो निरनुग्रोशः शङ्के मद्भाग्यसंक्षयात् राक्षसानां जनस्थाने सहस्राणि 14 येनैकेन निरस्तानि समां किं नाभिबध्यते निरुद्धा रावणेनाहम् अल्पवीर्येण रक्षसा समर्थः खलु मे भर्ता रावणं हन्तुमाहवे विराधो दण्डकारण्ये येन राक्षसपुङ्गवः रणे रामेण निहतः समां किं नाभिपद्यते कामं मध्ये समुद्रस्य लङ्केयं दुष्प्रदर्शना न तु राघवबाणानां गतिरोधीह विद्यते किं नु तत्कारणं येन रामो दृढपराक्रमः रक्षसापहृतां भार्याम् इष्टां नाभ्यवपद्यते इहस्तां मां न जानीते शङ्के लक्ष्मणपूर्वजः जानन्नपि हि तेजस्वी दर्शनं मर्शयिष्यति कृतेति योऽधिगत्वा मां राघवाय निवेदयेत् कृत्रराजोऽपि सरणे रावणेन निपातितः कृतेति योऽधिगत्वा मां राघवाय निवेदयेत् कृत्रराजोऽपि सरणे रावणेन निपातितः कृतं कर्म महत्तेन मां तथाप्यवपत्यता तिष्ठता रावणद्वन्द्वे वृद्धेनापि जटायुषा यदि मामिह जानीयात् वर्तमानां स राघवः अद्य बाणैरभिक्रुद्धः पुर्यालोकम् अराक्षसं विदमेच्च पुरीं लङ्कां शोषयेच्च महोदधिं रावणस्य च नीचस्य कीर्तिं नाम च नाशयेत् ततो निहतनाथानां राक्षसीनां गृहे गृहे यथाहमेवं रुदति तथा भूयो न संशयः अन्विष्य रक्षसां लङ्कां कुर्यात् रामः स लक्ष्मणः न हि ताभ्यां रिपुर्दृष्टो मुहूर्तम् अपि जीवति चिता धूमकुलपता कृत्रमण्डलसङ्कुला अचिरेण तु लङ्केयं श्मशानसदृशी भवेत् अचिरेणैव कालेन प्राप्स्याम्येव मनोरथं दुष्प्रसादानोऽयमाभाति सर्वेषां वो विपर्ययः यादृशानीह दृश्यन्ते लङ्कायामशुभानि वै अचिरेणैव कालेन
भविष्यति हतप्रभा नूनं लङ्कां हते पापे रावणे राक्षसादमे शोषं यास्यति दुर्दर्शा प्रमदा विधवायता पुण्योत्सवसमुद्धा च नष्टभर्त्री स राक्षसी भविष्यति पुरी लङ्का नष्टभर्त्री यताङ्गना नूनं राक्षसकन्यानां रुदन्तीनां गृहे गृहे श्रोष्यामि न चिराद्येव दुःखार्तानाम् इह ध्वनिम् सान्धकाराः दोत्योता हतराक्षसपुङ्गवा भविष्यति पुरी लङ्का निर्दग्धा रामसायकैः यदि नाम सशूरो मां रामो रक्तान्दलोचनः जानीयात् वर्तमानां हि रावणस्य निवेशने अनेन तु नृशंसेन रावणेनादमेन मे समयो यस्तु निर्दिष्टः तस्य कालोऽयमागतः अनेन तु नृशंसेन रावणेनादमेन मे समयो यस्तु निर्दिष्टः तस्य कालोऽयमागतः स च मे विहितो मृत्युः अस्मिन् दुष्टेन वर्तते अकार्यं येन जानन्ति नैरुदा पापकारिणः अधर्मात् तु महोत्पातो भविष्यति साम्प्रतं नैते धर्मं विजानन्ति राक्षसापिशिताशनाः ध्रुवं मां प्रादराशार्धे राक्षसः कल्पयिष्यति साहं कथं करिष्यामि तं विना प्रियदर्शनं रामं रक्तान्तनयनम् अपश्यन्ति सुदुःखिता यदि कश्चित् प्रदाता मे विषस्याद्य भवेदिह क्षिप्रं वै वस्वतं देवं पश्येयं पतिना विना न जानाज्जीवितं रामः समां लक्ष्मणपूर्वजः जानन्तौ तौ न कुर्यातां नोर्व्यां हि मम मार्गणं नूनं ममैव शोकेन स वीरो लक्ष्मणाग्रजः जानन्तौ तौ न कुर्यातां नोर्व्यां हि मम मार्गणं नूनं ममैव शोकेन स वीरो लक्ष्मणाग्रजः देवलोकं मितो यातः त्यक्त्वा देहं महीतले धन्या देवाः गन्धर्वाः सिद्धाश्च परमर्षयः मम पश्यन्ति ये नातं रामं राजीवलोचनम् अथवा न हि तस्यार्थो धर्मकामस्य धीमतः मया रामस्य राजर्षेः भार्यया परमात्मनः दृश्यमाने भवेत् प्रीतिः सौहृदं नास्त्यपश्यतः नाशयन्ति कृतघ्नास्तु न रामो नाशयिष्यति किं तु मे न गुणात् केचित् किं वा भाग्यक्षयो मम याहं सीदामि रामेण हीना मुख्येन भामिनी श्रेयो मे जीवितान्मर्तुं विहीनाया महात्मनः रामात् कृष्टचारित्रात् शूरात् शत्रुनिबर्हणात् अथवा न्यस्तशस्त्रौ तौ वने मूलपलासिनौ भ्रातरौ हिना श्रेष्ठौ संवृत्तौ वनगोचरौ अथवा राक्षसेन्द्रेण रावणेन दुरात्मना छद्मना चादितौ शूरौ भ्रातरौ रामलक्ष्मणौ स अहमेवं गते काले मर्तुमिच्छामि सर्वथा न च मे विहितो मृत्युः अस्मिन् दुःखेति वर्तते धन्याः खलु महात्मानो मुनयस्त्यक्तकिल्बिषाः जितात्मानो महाभागा येषां नस्तप्रिया प्रिये प्रियान्न सम्भवे दुःखम् अप्रियात् अधिकं भयं ताभ्यां हि ये वियुज्यन्ते नमस्तेषां महात्मनां साहं त्यक्ता प्रियाहेन रामेण विदितात्मना प्राणां त्यक्ष्यामि पापस्य
रावणस्य गतावशम् इत्याशे श्रीमद् रामायणे सुन्दरकाण्डे षड्विंशः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। श्री आंजनेय मूर्ति की जय। सद्गुरुनाथ महाराज की जय।